निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ गं गणपतये नमः। क्षिप्रं भवति धर्मात्मा शश्वशान्तिः गच्छति तं तेन प्रतिजानीहि अमे भक्ता प्रणश्यते मां हि पार्थविपाचिन्य ये अपि स्युः पापयोनयः स्त्रियो वैश्याः सदा शूद्राः के अपि यान्ति पराङ्गतिम् अनित्यमसुखं लोकम् हिमं प्राज्ञपदस्वमाम मन्मना भव मद्भक्तो मज्जाजी मां नमस्कुरु मां हे वैश्यसि दुःखैवम् आत्मानं मत्पराय नमः। ओम श्री कृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता सप्तमो अध्यायः ज्ञानविज्ञानयोगः। श्री भगवान् उवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि